आदौ कर्मप्रसङ्गात् कलयति कलुषं मातृकुक्षौ स्थितं मां विण्मोत्र क्वथयति नितरां जाठरो जातवेदाः यद्यद्वै तत्र दुःखम् व्यथयति नितरां शक्यते केन वक्तुम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो बाल्ये दुःखातिरेको मललुलितवपुः स्तन्यपाने पिपासा नो शक्तश्चेन्द्रियेभ्यो भवगुणजनिता जन्तवो मां तु नानारोगादिदुःखात् रुदनपरवशः शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो प्रौढोऽहं यौवनस्थो विषय विषधरैः पञ्चभिर्म दष्टो नष्टो विवेकः सुसधनयुवति स्वादुसौख्ये निषण्णः शैवी चिन्ताविहीनम् मम हृदयमहो मानगर्वाधिरूढम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो वार्धक्ये चेन्द्रियाणां विगतगतिमती चाधिदैवादितापै पापैरोगैर्वियोगै त्वनवसि तव वपुः प्रौढिहीनम् च दीनम् मिथ्यामोहाभिलाषैः भ्रमति मम मनो धूर्जटिर्ध्यानशून्यम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो नो शक्यं स्मार्तकर्म प्रतिपदगहनप्रत्यवायाकुलाख्यम् श्रौते मे द्विजकुलविहते ब्रह्ममार्गे सुसारे नास्था धर्मे विचारश्रवणमननयो किं निदध्यासितव्यम् क्षन्तव्यो मे परादः शिव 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 भो श्रीमहादेव शम्भो स्नात्वा प्रत्युषकाले स्नपनविधिविधौ नाहृतं गाङ्गतोऽयम् पूजार्थं वा कदाचिद् बहुतरगहने अखण्डबिल्विदलं वा नानीता पद्ममाला सरसि विकसिता गन्धपुष्पे त्वदर्थम् क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो दुग्धैर्मध्वाज्ययोक्तैर्दधि नैव लिङ्गम् नो लिप्तं चन्दनाद्यै कनकविरचितैः पूजितं न प्रसूनैः धूपैः कर्पूरदीपै विविधरसयुतैः नैव भक्ष्योपहारैः क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो ध्यात्वा चित्ते शिवाख्यम् प्रचुरतरधनम् नैव दत्तम् द्विजेभ्यो हव्यं ते लक्षसङ्ख्यैः हुतवहद्वदने नार्पितं बीजमन्त्रैः नो तप्तं गाङ्गतीरे व्रतजपनियमैः रुद्रजाप्यैर्नवेदैः क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो स्थित्वा स्थाने सरोजे प्रणवमयमरुत् कुम्भिते सूक्ष्ममार्गे शान्ते स्वान्ते प्रलीने प्रकटितविभवे दिव्यरूपे पराख्ये लिङ्गं ते ब्रह्मवाच्यं सकलतनुगतं शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो नग्नो त्रिगुणविरहितो ध्वस्तमोहान्धकारो नासाग्रोऽन्यस्तदृष्टिर्विदित भव नैव दृष्टः कदाचित् उन्मन्यावस्थयात्वान् विगतकलिमलं विगतकलिमलम् शङ्करम् न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो शेखरे स्मर हरे गङ्गाधरे शङ्करे सर्पैर्भूषितकण्ठकर्णविवरे नेत्रोऽथ वैश्वानरे दन्तेत्वकृतसुन्दराम्बरधरे त्रैलोक्यसारे हरे कुरु चित्तवृत्तिमखिलाम् अन्यैस्तु किं कर्मभिः किं वानेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किम् किं वा पुत्रकलत्रमित्रपशुभिर्देहेन गेहेन किम् ज्ञात्वैतत्क्षणभङ्गुरम् सपदि रेत्याज्यम् मनो दूरतः स्वात्मार्थम् गुरुवाक्यतो भज भज श्रीपार्वतीवल्लभम् आयुर्नश्यति पश्यताम् प्रतिदिनम् क्षयम् यौवनम् प्रत्यायान्ति गताः पुनर्नदिवसाः कालो जगद्भक्षकः लक्ष्मीस्तोयतरङ्गभङ्गचपला च पला जीवितम् तस्मान् मां शरणागतं शरणद त्वं रक्ष रक्षाधुना करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधम् विहितमविहितं वा क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो